जानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरधिगर्भे अन्तः बहुधा विजायते तस्य धीराः परिदानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवानां पुरोहितः पूर्वो यो देवेभ्यो दातः नमो रुजाय ब्राह्मये ऋजं ब्राह्मं जनयन्तः देवा अग्रे ददब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा सहस्रशीरं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं प्रभुं नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं पराजनं नारायणपरं ब्रह्मदत्तं नारायणः परः नारायणपरो ज्योतिरात्मा नारायणः परः यच्च किञ्चित् जगत्यस्मिन् दृश्यते श्रूयते पिबा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्दं विश्वशम्भुवं पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधो निष्ट्या वितस्यान्तुनाभ्यामुपतिष्ठति हृदयद्विश्वस्यायतनं महत् सन्ततगुं शिराभिस्तुलम्बत्या कोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् लग्ने विश्व